शृगालः एकः शृगालः वनं गच्छति एकः शृगालः वनं गच्छति पिपासा तस्य बुभुक्षा पिपासया बुभुक्षया वनं गच्छति सः वनं गच्छति किमपि न लभते तत्र गच्छति किमपि न लभते इतोपि गच्छति किमपि न लभते इतोपि गच्छति किमपि न लभते श्रान्तः जायते खिन्नः जायते सः श्रान्तः जायते खिन्नः जायते किं च करोति सः किं च करोति वामतः पश्यति दक्षिणतः पश्यति अग्रतः पश्यति पृष्ठतः पश्यति वामतः पश्यति दक्षिणतः पश्यति अग्रतः पश्यति पृष्ठतः पश्यति स्वेदः जायते तृषा जायते तस्य स्वेदः जायते तृषा जायते किं च पश्यति सः किं च पश्यति किं च पश्यति सः किं च पश्यति पश्यति द्राक्षालता सः पश्यति द्राक्षाफलम् पश्यति द्राक्षालता सः पश्यति द्राक्षाफलम् उपरि उपरि लतासु दृश्यते च तत्फलम् उपरि उपरि लतासु दृश्यते च तत्फलम् अनुक्षणं तन्मुखे रसः जायते अनुक्षणं तन्मुखे रसः जायते किं च करोति सः किं च करोति किं च करोति सः किं च करोति एकवारम् उत्पतति द्विवारम् उत्पतति त्रिवारम् उत्पतति पुनः पुनः उत्पतति एकवारम् उत्पतति द्विवारम् उत्पतति त्रिवारम् उत्पतति पुनः पुनः उत्पतति स्वेदः जायते श्रमः जायते तस्य स्वेदः जायते श्रमः जायते किं कथयति सः किं कथयति किं कथयति सः किं कथयति आम्लं द्राक्षाफलम् आम्लं द्राक्षाफलम् आम्लं द्राक्षाफलम् आम्लं द्राक्षाफलम् इत्येवं कथयति सः पलायते इत्येवं कथयति सः पलायते